मणिनगर श्री स्वामिनारायण गादी संस्थान, श्री स्वामिनारायण मंदिर, मणिनगर, अहमदाबाद, गुजरात, भारत प्रस्तुत करता है सांख्य कारिका। संस्कृत श्लोक। प्रेरक श्री स्वामिनारायण गादी के प्रवर्तमान आचार्य ज्ञान महोदधि श्री जितेंद्रिय प्रियदास जी स्वामी जी महाराज। सांख्य शास्त्र प्रतिपादित ज्ञानस्य उपादेयता। दुःखत्रयाभिघाता जिज्ञासा तदभिघातके हेतौ दृष्टे सा पार्था चेन्नैकान्तात्यन्ततो भावात्। वैदिकोपायस्यानुपादेयता। दृष्टवदानुश्रविकः सह्यविशुद्धिक्षयातिशययुक्तः तद्विपरीतः श्रेयान् व्यक्ताव्यक्तज्ञविज्ञानात्। प्रमेयति येन पंचविंशति तत्त्वपरिचयः। मूलप्रकृतिरविकृतिर्महदाद्यः प्रकृतिविकृतयः सप्त षोडशकस्तु विकारो न प्रकृतिर्न विकृतिः पुरुषः। त्रिविध प्रमाण वर्णनम। दृष्टमनुमानमाप्तवचनं च सर्वप्रमाणसिद्धत्वात् त्रिविधं प्रमाणमिष्टं प्रमेयसिद्धिः प्रमाणाद्धि। प्रमाणत्रयलक्षणम्। प्रतिविषयाध्यवसायो दृष्टं त्रिविधमनुमानमाख्यातं तल्लिङ्गलिङ्गिपूर्वकमाप्त श्रुतिराप्तवचनन्तु। प्रमाणानामुपयोगः। सामान्यतस्तु दृष्टादतीन्द्रियाणां प्रतीतिरनुमानात् तस्मादपि चासिद्धं परोक्षमाप्तागमात् सिद्धम्। सतोऽप्यनुपलब्धिहेतवः। अतिदूरात् सामीप्यादिन्द्रियघातान्मनो नवस्थानात् सौक्ष्म्यात् व्यवधानादभिभवात् समानाभिहाराच्च। सौक्ष्म्यात्तदनुपलब्धिर्नाभावात् कार्यतस्तदुपलब्धिः महदादितच्च कार्यं प्रकृतिविरूपं सरूपं च। सत्कार्यवादस्थापनम्। असद्करणादुपादानग्रहणात् सर्वसम्भवाभावात् सक्तस्य शक्यकरणात् कारणभावाच्च सत्कार्यम्। व्यक्ताव्यक्तयोः वैधर्म्यम्। हेतुमदनित्यमव्यापि सक्रियमनेकमाश्रितं लिङ्गं सावयवं परतन्त्रं व्यक्तं विपरीतमव्यक्तम्। व्यक्ताव्यक्तयोः साधर्म्यं पुरुषेण वैधर्म्यञ्च। त्रिगुणमविवेकी विषयः सामान्यमचेतनं प्रसवधर्मी व्यक्तं तथा प्रधानं तद्विपरीतस्तथा च पुमान्। गुणस्वरूपनिरूपणम्। प्रीत्यप्रीतिविषादात्मकाः प्रकाशप्रवृत्तिनियमार्थाः
अन्योन्याभिभवाश्रय जननमिथुनवृत्तयश्च गुणाः सत्वं लघुप्रकाशकमिष्टमुपष्टम्भकं चलञ्च रजः गुरुवर्णकमेव तमः प्रदीपवच्चार्थतो वृत्तिः। अविवेकित्वादिसिद्धिः प्रधानसिद्धिश्च अविवेक्यादिः सिद्धस्त्रैगुण्यात्तद्विपर्ययाभावात् कारणगुणात्मकत्वात् कार्यस्याव्यक्तमपि सिद्धम्। अव्यक्तकारणसिद्धौ हेतूपन्यासः भेदानां परिमाणात् समन्वयाच्छक्तितः प्रवृतेश्च कारणकार्यविभागादविभागाद्वैश्वरूपस्य कारणमस्त्यव्यक्तं प्रवर्तते त्रिगुणतः समुदायाच्च परिणामतः सलिलवत् प्रतिगुणाश्रयविशेषात्। पुरुषसिद्धिः सङ्घातपरार्थत्वात् त्रिगुणादिविपर्ययादधिष्ठानात् पुरुषोऽस्ति भोक्तृभावात् कैवल्यार्थं प्रवृत्तेश्च। पुरुषबाहुल्यं जन्ममरणकरणानां प्रतिनियमादयुगपत् प्रवृत्तेश्च पुरुषबाहुत्वं सिद्धं त्रैगुण्यविपर्ययाच्चैव। पुरुषस्य धर्मः तस्माच्च विपर्यासात् सिद्धं साक्षित्वमस्य पुरुषस्य कैवल्यं माध्यस्थ्यं द्रष्टृत्वं कर्तृभावश्च। पुरुषस्य कर्तृता भ्रमः तस्मात् तत्संयोगादचेतनं चेतनावदिवलिङ्गं गुणकर्तृत्वे च तथा कर्तेव भवत्युदासीनः। प्रकृतिपुरुषसंयोगे हेतुः पुरुषस्य दर्शनार्थं कैवल्यार्थं तथा प्रधानस्य पङ्वन्धवदुभयोरपि संयोगस्तत्कृतः सर्गः। सृष्टिक्रमः प्रकृतेर्महांस्ततोङ्कारस्तस्मात् गणश्च षोडशकः तस्मादपि षोडशकात् पञ्चभ्यः पञ्चभूतानि। बुद्धैर्लक्षणं धर्माश्च अध्यवसायो बुद्धिर्धर्मो ज्ञानं विराग ऐश्वर्यं सात्विकमेतद्रूपं तामसमस्माद्विपर्यस्तम्। अहङ्कारलक्षणं ततः सर्गप्रवृत्तिश्च अभिमानोऽहङ्कारस्तस्माद्द्विविधः प्रवर्तते सर्गः एकादशकश्च गणस्तन्मात्रः पञ्चकश्चैव। द्विविधा सृष्टिः सात्विक एकादशकः प्रवर्तते वैकृतादहङ्कारात् भूतादेस्तन्मात्रः सतामसस्तैजसादुभयम्। इन्द्रियविभागः बुद्धीन्द्रियाणि चक्षुः श्रोत्रघ्राणरसनत्वगाख्यानि
वाक्पाणिपादपायूपस्थानि कर्मेन्द्रियाण्याहुः मनसः इन्द्रियत्वं तल्लक्षणं च उभयात्मकमत्र मनः संकल्पकमिन्द्रियञ्च साधर्म्यात् गुणपरिणामविशेषान्नानात्वं बाह्यभेदाश्च इन्द्रियाणां वृत्तयः रूपादिषु पञ्चानामालोचनमात्रमीष्यते वृत्तिः वचनादानविहरणोत्सर्गानन्दाश्च पञ्चानाम् अन्तःकरणस्य वृत्तिद्वैविध्यम् स्वालक्षण्यं वृत्तिस्त्रयस्य शैषा भवत्यसामान्या सामान्यकरणवृत्तिः प्राणाद्यावायवः पञ्च वृत्तीनां क्रमिकता युगपच्चतुष्टयस्य तु वृत्तिः क्रमशश्च तस्य निर्दिष्टा दृष्टे तथाप्यदृष्टे त्रयस्य तत्पूर्विका वृत्तिः पुरुषार्थहेतुना करणानां प्रवृत्तिः स्वां स्वं प्रतिपद्यन्ते परस्पराकूतहेतुकां वृत्तिं पुरुषार्थ एव हेतुर्न केनचित् कार्यते करणम् करणलक्षणं तत्कार्यञ्च करणं त्रयोदशविधं तदाहरणधारणप्रकाशकरं कार्यं च तस्य दशधाहार्यं धार्यं प्रकाश्यञ्च बाह्य अभ्यन्तररूपेण करणविभागः अन्तःकरणं त्रिविधं दशधा बाह्यं त्रयस्य विषयाख्यं साम्प्रतकालं बाह्यं त्रिकालमाभ्यन्तरं करणम् बाह्य इन्द्रियाणां विषयाः बुद्धीन्द्रियाणि तेषां पञ्चविशेषा विशेषविषयाणि वाग्भवति शब्दविषया शेषाणि तु पञ्चविषयाणि करणेषु मिथः गुणप्रधानभावः शान्तःकरणा बुद्धिः सर्वं विषयमवगाहते यस्मात् तस्मात् त्रिविधं करणं द्वाराणि शेषाणि बुद्धेः प्राधान्यम् एते प्रदीपकल्पाः परस्परविलक्षणा गुणविशेषाः कृत्स्नं पुरुषस्यार्थं प्रकाश्य बुद्धौ प्रयच्छन्ति बुद्धिप्राधान्ये हेतुः सर्वं प्रत्युपभोगं यस्मात् पुरुषस्य साधयति बुद्धिः सैव च विशिनष्टि पुनः प्रधानपुरुषान्तरं सूक्ष्मम् विशेषाणां त्रैविध्यम् तन्मात्राण्यविशेषास्तेभ्यो भूतानि पञ्च पञ्चभ्यः एते स्मृता विशेषाः शान्ता घोराश्च मूढाश्च सूक्ष्मा माता पितृजा सह प्रभूतैस्त्रिधा विशेषाः स्युः सूक्ष्मास्तेषां नियता माता पितृजा निवर्तन्ते
लिङ्गशरीरनिरूपणम् ऊर्वोत्पन्नमसक्तं नियतं महदादिसूक्ष्मपर्यन्तं संसरति निरुपभोगं भावैरधिवासितं लिङ्गम्। सूक्ष्मशरीरस्य स्थूलशरीर अपेक्षत्वम्। चित्रं यथाश्रयमृते स्थाणवादिभ्यो विना यथा छाया तद्वद्विना विशेषैर्न तिष्ठति निराश्रयं लिङ्गम्। सूक्ष्मशरीरस्य संसरणं नानारूपता। पुरुषार्थहेतुकमिदं निमित्तनैमित्तिकप्रसङ्गेन प्रकृतेर्विभुत्वयोगान्नटवद् व्यवतिष्ठते लिङ्गम्। भावानां विभागः। सांसिद्धिकाश्च भावाः प्राकृतिका वैकृताश्च धर्माद्याः दृष्टाः करणाश्रयिणः कार्याश्रयिणश्च कललाद्याः। निमित्त नैमित्तिक प्रसंगेन विविधा गतिः। धर्मेण गमनमूर्ध्वं गमनमधस्ताद्भवत्यधर्मेण ज्ञानेन चापवर्गो विपर्ययादिश्यते बन्धः। वैराग्यात् प्रकृतिलयः संसारो भवति राजसाद्रागात् ऐश्वर्यादविघातो विपर्ययात् तद्विपर्यासः। बुद्धिसर्ग निरूपणम्। एष प्रत्ययसर्गो विपर्ययाशक्तितुष्टिसिद्ध्याख्यः गुणवैषम्यविमर्दात् तस्य च भेदास्तु 50। पूर्वोक्त 50 भेद विवरणम्। पञ्चविपर्ययभेदा भवन्त्यशक्तिस्तु करणवैकल्यात् 28 तुष्टिर्नवधाष्टधा सिद्धिः। विपर्ययस्यावान्तरभेदाः। भेदस्तमसोऽष्टविधो मोहस्य च 10 महामोहः तामिस्रोष्टादशधा तथा भवत्यन्धतामिस्रः। अशक्तेः 28 भेदाः। एकादशेन्द्रियवदाः सह बुद्धिवधैर्शक्तिरुद्दिष्टा 17 बुद्धेर्विपर्ययात् तुष्टिसिद्धीनाम्। 9 तुष्टिः। आध्यात्मिक्यश्च 10 प्रकृत्युपादानकालभाग्याख्यः बाह्याविषयो परमात्पञ्च 9 तुष्टयोऽभिमताः। 8 सिद्धिः तत्प्रतिरोधकाः च। ऊह शब्दोऽध्ययनं दुःखविघातास्त्रयः सुहृत्प्राप्तिः दानं च सिद्धयोष्टौ सिद्धेः पूर्वोऽङ्कुशस्त्रिविधः। द्विविध सर्ग प्रयोजनम्। न विना भावैर्लिङ्गं न विना लिङ्गेन भावनिर्वृत्तिः लिङ्गाख्यो भावाख्यस्तस्मात् द्विविधः प्रवर्तते सर्गः। भौतिक सर्ग निरूपणम्। अष्टविकल्पो दैवस्तैर्यज्ञो नश्च 5 भवति
मानुष्यश्चैकविधः समासतो भौतिकः सर्गः। सात्विकादि सृष्टयः। ऊर्ध्वं सत्त्वविशालस्तमो विशालश्च मूलतः सर्गः। मध्ये रजो विशालो ब्रह्मादिस्तम्भपर्यन्तः। दुःखकारणम् तत्र जरामरणकृतं दुःखं प्राप्नोति चेतनः पुरुषः। लिङ्गस्याविनिवृत्तेस्तस्मात् दुःखं स्वभावेन। पुरुषार्थः प्रकृतिसर्गः। इत्येष प्रकृतिकृतौ महदादिविशेषभूतपर्यन्तः प्रतिपुरुषविमोक्षार्थं स्वार्थ इव परार्थ आरम्भः। जडस्य अपि प्रधानस्य प्रवृत्तौ उदाहरणम्। वत्सविवृद्धिनिमित्तं क्षीरस्य यथा प्रवृत्तिरग्नस्य पुरुषविमोक्षनिमित्तं तथा प्रवृत्तिः प्रधानस्य। पुरुषविमोक्षाय एव प्रकृतेः प्रवर्तनम्। औत्सुक्यनिवृत्त्यर्थं यथा क्रियासु प्रवर्तते लोकः पुरुषस्य विमोक्षार्थं प्रवर्तते तद्वदव्यक्तम्। प्रकृतेः स्वत एव निवृत्तिः। रङ्गस्य दर्शयित्वा निवर्तते नर्तकी यथा नृत्यात् पुरुषस्य तथात्मानं प्रकाश्य निवर्तते प्रकृतिः। प्रकृतेः निःस्वार्थसाधनम्। नानाविधैरुपायैरुपकारिण्यनुपकारिणः पुंसः गुणवत्यगुणस्य सतस्तस्यार्थमपार्थकं चरति। प्रकृतेः अतिसौकुमार्यम्। प्रकृतेः सुकुमारतरं न किञ्चिदस्तीति मे मतिर्भवति। या दृष्टास्मीति पुनर्न दर्शनमुपैति पुरुषस्य। प्रकृतेः एव बन्धमोक्षौ न पुरुषस्य। तस्मान्न बध्यतेऽद्धा न मुच्यते नापि संसरति कश्चित्। संसरति बध्यते मुच्यते च नानाश्रया प्रकृतिः। प्रकृतेः बन्धमोक्षयोः हेतुः। रूपैः सप्तभिरेव तु बध्नात्यात्मानमात्मना प्रकृतिः। सैव च पुरुषार्थं प्रतिविमोचयत्येकरूपेण। तत्त्वाभ्यासाच् ज्ञानोदयः। एवं तत्त्वाभ्यासान्नास्मि न मे नाहमित्यपरिशेषम्। अविपर्ययाद्विशुद्धं केवलमुत्पद्यते ज्ञानम्। ज्ञानेन वास्तविकं स्वरूपदर्शनम्। तेन निवृत्तप्रसवामर्थवशात् सप्तरूपविनिवृत्तां प्रकृतिं पश्यति पुरुषः प्रेक्षकवद्वस्थितः स्वस्थः। प्रकृतिसाक्षात्कारात् सर्गनिवृत्तिः। दृष्टामयेत्युपेक्षक एको दृष्टाहमीत्युपरमत्यन्या। सति संयोगे पितयोः प्रयोजनं
नास्ति सर्गस्य। सम्यक् ज्ञानेन जीवन मुक्तिः। सम्यग् ज्ञानाधिगमात् धर्मादीनां कारणप्राप्तौ तिष्ठति संस्कारवशात् चक्रभ्रमवद् धृतशरीरः। प्रधाननिवृत्तौ पुरुषस्य कैवल्याप्तिः। प्राप्ते शरीरभेदे चरितार्थत्वात् प्रधानविनिवृत्तौ एकान्तिकमात्यन्तिकमुभयं कैवल्यमाप्नोति। फलस्तुतिः। पुरुषार्थज्ञानमिदं गुह्यं परमर्षिणा समाख्यातं। स्थित्युत्पत्तिप्रलयाश्चिन्त्यन्ते यत्र भूतानाम्। एतत् पवित्रमत्र्यं मुनिरासुरयेऽनुकम्पया प्रददौ। आसुरिरपि पञ्चशिखाय तेन च बहुधा कृतं तन्त्रम्। शिष्यपरम्परयागतमीश्वरकृष्णेन चैतदार्याभिः संक्षिप्तमार्यमतिना सम्यग्विज्ञाय सिद्धान्तम्। सप्तत्यां किल येऽर्थास्तेऽर्थाः कृत्स्नस्य षष्टितन्त्रस्य। आख्यायिकाविरहिताः परवादविवर्जिताश्चापि। इति श्रीमद् ईश्वरकृष्णकृता सांख्यकारिका समाप्ता।